श्री बाला त्रिपुर सुन्दरी देवी अष्टोत्तर शतनामावली। ॐ कल्याण्यै नमः। ॐ त्रिपुरायै नमः। ॐ बालायै नमः। ॐ मायायै नमः। ॐ त्रिपुरसुन्दर्यै नमः। ॐ सुन्दर्यै नमः। ॐ सौभाग्यवत्यै नमः। ॐ क्लींकार्यै नमः। ॐ सर्वमङ्गलायै नमः। ॐ ह्रींकार्यै नमः। ॐ स्कन्दजनन्यै नमः। ॐ परायै नमः। ॐ पञ्चदशाक्षार्यै नमः। ॐ त्रिलोक्यै नमः। ॐ मोहनदीशायै नमः। ॐ सर्वेश्यै नमः। ॐ सर्वरूपिण्यै नमः। ॐ सर्वसंक्षोभिण्यै नमः। ॐ पूर्णायै नमः। ॐ नवमुद्रेश्वर्यै नमः। ॐ शिवायै नमः। ॐ अनङ्गकुसुमायै नमः। ॐ कात्यायन्यै नमः। ॐ अनङ्गायै नमः। ॐ भुवनेश्वर्यै नमः। ॐ जप्यायै नमः। ॐ स्तव्यायै नमः। ॐ श्रुत्यै नमः। ॐ नित्यायै नमः। ॐ नित्यक्लिन्नायै नमः। ॐ अमृतोद्भवायै नमः। ॐ मोहिन्यै नमः। ॐ परमायै नमः। ॐ आनन्दायै नमः। ॐ कामेश्यै नमः। ॐ कलायै नमः। ॐ कलावत्यै नमः। ॐ भगवत्यै नमः। ॐ पद्मरागकिरीटिन्यै नमः। ॐ सौगन्धिन्यै नमः। ॐ सरिद्वेण्यै नमः। ॐ मन्त्रिण्यै नमः। ॐ मन्त्ररूपिण्यै नमः। ॐ तत्त्वत्रय्यै नमः। ॐ तत्त्वमय्यै नमः। ॐ सिद्धायै नमः। ॐ त्रिपुरवासिन्यै नमः। ॐ श्रियै नमः। ॐ मत्यै नमः। ॐ महादेव्यै नमः। ॐ कौलिन्यै नमः। ॐ परदेवतायै नमः। ॐ कैवल्यरेखायै नमः। ॐ वसिन्यै नमः। ॐ सर्वेश्यै नमः। ॐ सर्वमातृकायै नमः। ॐ विष्णुस्वस्त्रे नमः। ॐ देवमात्रे नमः। ॐ सर्वसम्पत्प्रदायिन्यै नमः। ॐ किङ्कार्यै नमः। ॐ मात्रे नमः। ॐ गीर्वाण्यै नमः। ॐ सुरापानानुमोदिन्यै नमः। ॐ आधारायै नमः। ॐ हितपत्निकायै नमः। ॐ स्वादिष्ठानसमाश्रयायै नमः। ॐ अनाहताब्जनिलयायै नमः। ॐ मणिपूरसमाश्रयायै नमः। ॐ आज्ञायै नमः। ॐ पद्मसनासिनायै नमः। ॐ विशुद्धस्थलसंस्थितायै नमः। ॐ अष्टात्रिंशत्कलामूर्तये नमः। ॐ सुषुम्नायै नमः। ॐ चारुमध्यमायै नमः। ॐ योगेश्वर्यै नमः। ॐ मुनिध्येयायै नमः। ॐ परब्रह्मस्वरूपिण्यै नमः। ॐ चतुर्भुजायै नमः। ॐ चन्द्रचूडायै नमः। ॐ पुराणगमरूपिण्यै नमः। ॐ ऐङ्कारविद्यायै नमः। ॐ महाविद्यायै नमः। ॐ तरुणायै नमः। ॐ पञ्चप्रणवरूपिण्यै नमः। ॐ भूतेश्वर्यै नमः। ॐ भूतमह्यै नमः। ॐ पञ्चषद्वर्णरूपिण्यै नमः। ॐ षोडशन्यासमहाभूषायै नमः। ॐ कामाक्ष्यै नमः। ॐ दशमातृकायै नमः। ॐ आधारशक्त्यै नमः। ॐ तरुण्यै नमः। ॐ लक्ष्म्यै नमः। ॐ त्रिपुरभैरव्यै नमः। ॐ शाम्भव्यै नमः। ॐ सच्चिदानन्ददायै नमः। ॐ सच्चिदानन्दरूपिण्यै नमः। ॐ माङ्गल्यदायिन्यै नमः। ॐ मान्यायै नमः। ॐ सर्वमङ्गलकारिण्यै नमः। ॐ योगलक्ष्म्यै नमः। ॐ भोगलक्ष्म्यै नमः। ॐ राज्यलक्ष्म्यै नमः। ॐ त्रिकोणगायै नमः। ॐ सर्वसौभाग्यसम्पन्नायै नमः। ॐ सर्वसम्पत्तिदायिन्यै नमः। ॐ नवकोणपुरवासायै नमः। ॐ बिन्दुत्रयसमन्वितायै नमः। इति श्री बाला त्रिपुरसुन्दरी अष्टोत्तरशतनामावली सम्पूर्णम्।